श्रीगणेशाय नमः। अंगारकः शक्तिधरो लोहितांगोधरासुतः कुमारो मंगलो भौमो महाकायो धनप्रदः ऋणहर्ता दृष्टिकर्ता रोगकृद्रोगनाशनः विद्युत्प्रभो व्रणकरः कामदो धनरत्कुजः सामगानप्रियो रक्त वस्त्रो रक्तामलेक्षणः लोहितो रक्तवर्णश्च सर्वकर्मावबोधकः रक्तमाल्यधरो हेम कुण्डलो ग्रहनायकः नामान्येतानि भौमस्य यः पठेत् सततं नरः ऋणं तस्य च दुर्भाग्यं दारिद्र्यं च विनश्यति धनं प्राप्नोति विपुलं स्त्रियं चैव मनोरमां वंशोद्योतकरं पुत्रं लभते नात्र संशयः योर्चयेदन् हि भौमस्य मण्डलं बहुपुष्पकैः सर्वा नश्यन्ति पीडाश्च तस्य ग्रहकृता ध्रुवम्।